जय गुरुजी। अथ श्री शिव महापुराणे सप्तम्या वायवीय संहिता उत्तरभाग। अथ सप्तमोऽध्यायः। उपमन्यु उवाच। शक्ति स्वाभाविकी तस्य विद्या विश्वविलक्षणा एकानेकस्य रूपेण भाति भानोरिव प्रभा अनन्ता शक्तयो यस्या इच्छा ज्ञान क्रियादय मायाद्याश्वाभवन् हेर्विर् स्फुलिङ्गा यथा तथा सदाशिवेश्वराद्या हि विद्या विद्वेश्वरादय अभवन् पुरुषाश्वास्या प्रकृतिश्च परात्परा महदादिविशेषान्ता स्वजाद्याश्वापि मूर्तय यच्चान्यदस्ति तत्सर्वं तस्या कार्य न संशय सा शक्ति सर्वगा सूक्ष्मा प्रबोधानन्दरूपिणी शक्तिमानुच्यते देव शिव शीतांशुभूषण वेद्य शिव शिवा विद्या प्रज्ञा चैव श्रुतिस्मृति धृतिरेषा स्थितिर्निष्ठा ज्ञानेच्छा कर्मशक्तय आज्ञा चैव परं ब्रह्म द्वे विद्ये च परापरे शुद्धविद्या शुद्धकला सर्वं शक्तिकृतं यत् माया च प्रकृतिर्जीवो विकारो विकृतिस्यथा असच्च सच्च यत्किञ्चित् या सर्वमिदं ततं सा देवी मायया सर्वं ब्रह्माण्डं सचराचरं मोहयत्यप्रयत्नेन मोचयत्यपि लीलया अनया सह सर्वेश सप्तविंश प्रकारया विश्वं व्याप्य स्थितस्तस्मान् मुक्तिरत्र प्रवर्तते मुमुक्षुवः पुरा केचिन् मुनयो ब्रह्मवादिनः संशयाविष्टमनसो विमृशन्ति यथा तथं किं कारणं कुतो जाता जीवाम केन वा वयं कुत्रास्माकं सम्प्रतिष्ठा केन वाधिष्ठिता वयं केन वर्तामहे स्वसुखे श्यवन्येषु चानिशम् अविलंजया च विश्वस्य व्यवस्था केन वा कृता कालस्य भावो नियतिर्दृच्छा नात्र युज्यते भूतानि योनिपुरुषो योगी चैषां परोऽथवा अचेतनत्वत्कालादे श्वेतनत्वेऽपि चात्मन सुखदुःखानि भूत्वाद ईशत्वाद्विचार्यते तदयान योगानुगता प्रपश्यच्छक्तिमैश्वरीं पाशविच्छेदिकां साक्षात् त्रिगुण्डां स्वगुणैर्भूषम् तथा विच्छिन्नपाशास्ते सर्वकारणकारणं शक्तिमन्तं महादेवं पश्यन् दिव्यचक्षुषा यः कारणान्यशेषाणि कालात्मसहितानि च अप्रमेयोनया शक्त्या सकलं योधितिष्ठति ततः प्रसादयोगेन योगेन परमेण च दृष्टेन भक्तियोगेन दिव्यां गतिमवाप्नुयुः तस्मात् सः तथा शक्त्या यदि पश्यन्ति ये शिवं तेषां शाश्वती शान्तिर्नेतरेषामिति श्रुति न हि शक्तिमतः शक्त्या विप्रयोगोऽस्ति जातुचित् तस्माच्छक्ते शक्तिमत्तस्दात्मया निवृत्तिर्द्रयो क्रमो विवक्षितो नूनं विमुक्तो ज्ञानकर्मणो प्रसादे सति सा मुक्तिर्यस्मात् करतले स्थिता देवो वा दानवो वापि पशुर्वा विहगोऽपि वा कीटो वाथ कृमिर्वापि मुच्यते तत्प्रसादत गर्भस्थो जायमानो वा बालो वा तरुणोऽपि वा वृद्धो वा म्रियमाणो वा स्वर्गस्थो वाथ नारकी पतितो वापि धर्मात्मा पंडितो मूढ एव वा प्रसादे तक्षणादेव मुच्यते नात्र संशय
अयोग्यानां च कारुण्यान् दत्तानां परमेश्वरं प्रसीदति न सन्देहो विगृह्य विधिमान् मलान् प्रसादादेव सा भक्ति प्रसादो भक्तिसम्भव अवस्थाभेदमुत्प्रेक्ष्य विद्वास्तत्र न मुह्यति प्रसादपूर्विका येयं भुक्तिमुक्तिविदायिनी नैव सा शक्यते प्राप्तुं नरैकेन जन्मना अनेकजन्मसिद्धानां श्रोतस्मार्तानुवर्तिनां विरक्तानां प्रबुधानां प्रसीदति महेश्वर प्रसन्ने सति देवेशे पशौ तस्मिन् प्रवर्तते अस्ति नाथो ममेत्यल्पा भक्तिर्बुद्धिपुरःसरा तपसा विविधैश्चैव धर्मे संयुज्यते नर तत्प्रयोगे तदभ्यासस्ततो भक्तिपरा भवेत् परया च तया भक्त्या प्रसादो लभ्यते पर प्रसादात् सर्वपाशेभ्यो मुक्तिर्मुक्तस्य निवृत्ति अल्पभावोऽपि यो मर्त्य सोऽपि जन्मत्रयात् पर न योनियन्त्रपीडाये भवेन्नैवात्र संशय साङ्गानगाच्च वा सेवा सा भक्तिरीति कथ्यते सा पुनर्भिद्यते त्रेद्या मनोवाकायसाधने शिवरूपादिचिन्ताया सा सेवा मानसी स्मृता जपादिर्वाचिकी सेवा कर्मपूजादिकायिकी सेयं त्रिसाधना सेवा शिवधर्मश्च कथ्यते स तु पञ्चविध प्रोक्त शिवेन परमात्मना तपः कर्म जपो ध्यानं ज्ञानं चेति समासत कर्मलिङ्गार्चनाद्यञ्च तपश्चान्द्रायणादिकं जपस्त्रिधा शिवाभ्यास चिन्ता ध्यानं शिवस्य तु शिवागमोक्तं यज्ञाज्ञं तदत्र ज्ञानमुच्यते श्रीकण्ठेन शिवेनोक्तं शिवायै च शिवागम शिवाश्रितानां करुण्याच्च यसामेकसाधनं तस्माद्विवर्धयेद्भक्तिं शिवे परमकारणे त्यजेच्च विषयासङ्गं श्रेयोर्धिमतिमान्नर इति श्रीशिवमहापुराणे सप्तम्या वायवीयसंहितायाम् उत्तरभाग शिवतत्त्वकथनं नाम 7मोऽध्यायः। जय गुरुजी।